मातङ्गिनीम् चन्द्रकलावतंसा आम्नाय प्राप्ति प्रतिपादितार्थ प्रबोधयन्तीम् प्रियमादरेण विनम्रदेवासुरमौलिरत्नैः नीराजितम् ते चरणारविन्दम् भजन्ति ये देवि महीपतीनाम् व्रजन्ति ते सम्पदमादरेण कृतार्थयन्तीम् पदवीम् पदाभ्याम् आस्फालयन्तीम् कृतवल्लकीम् ताम् मातङ्गिनी सद्धृदयाम् धिनोमि लीलाम् शुकाबद्धनिबम्बबिम्बाम्। ताली।